ओम नमो भगवते वासुदेवाय। शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयातितरतच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्मकृताय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यदा विनिमयो यत्र सर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदा वेद्यं वास्तवमत्र वस्तु शिवदं तावत्रयोन्मूलनं। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तक्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरगकादर आजुगाव पुत्रेति तन्मयतया तरवोऽभिनेदूतं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमतिदीर्षितां तमोन्दं संसारिणां करुणयाकपुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। ध्यानावस्थितगद्गदेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणाः देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासतां पुरतो मम। भूतैर्महद्भिर्य इमा पुरो विभुर्निर्माय चेदे यदमुषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृशिष्ट भगवान् भजांसि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। अथ तृतीयोऽध्यायः। नारद उवाच हिरण्यकशिपुराजन्नजेयन्मजरात्मवरम् आत्मानम् अपरतिद्वन्द्वम् एकराजं व्यधिस्तदा स देवे मन्दरद्रोण्यां तव परमदारुणम् ऊर्ध्वबाहुर्नभो दृष्टिः पादाङ्गुष्ठाश्रितावनिः जडादिदिद्दिभिरजे संवर्तार्क इवांशुभिः तस्मिन् स्तवस्तप्यमाने देवास्थानानि बेजिरे तस्य मूर्ध्नः समुद्भूतः सधूमोऽग्निस्तपोमयः त्यर्यङ्गूर्ध्वं मदो लोकान् अधपद्विक्ष्वगीरितः चक्षुभुर्नद्युदन्वन्दः सद्वीपाद्रिश्च चालपुः निपेदु सग्रहास्तार जज्ज्वलुश्च दिशो दश तेन तप्ता दिवं त्यक्त्वा ब्रह्मलोकं ययुःसुराः दात्रे विज्ञापयामासु देवदेव जगत्पदे दैत्येन्द्रस्तपसा तप्ता दिवि स्थातुं न शक्नुमः तस्य चोपशमं भूमन् विदेहि यदि मन्यसे लोकानयावन्यक्ष्यन्ति बलिकारास्तवादिबुः तस्यायं किल सङ्कल्पच्चरदो दुश्चरं तपः श्रूयतां किं न विदितस्तावादाविनिवेदितः सृष्ट्वा चराचरं निदं तपो योगः समाधिना अद्यास्ते सर्वधिष्णेभ्यः परमेष्टि निजासनं तदकं वर्धमानेन तपो योगः समाधिनः कालात्मनोश्च नित्यस्त्वात् साधयिष्ये तदात्मनः अन्यथेदं विदास्येकम् अयदा पूर्वमोजसा किमन्यैकालनिर्धूतैः कल्पान्ते वैष्णवादिभिः इति शुश्रुमनिर्बन्धं तपः परममास्थितः विदस्त्वानन्तरं युक्तं स्वयं त्रिभुवनेश्वरः तवासनं द्विजगवां पारमेष्टं जगत्पदे भवाय श्रेयसे भूत्यै क्षेमाय विजयाय च इति विज्ञापितो देवैर्भगवानात्मभूर्नृप परितो भृगुस्तक्षाद्यैर्युयौ दैत्यैश्वराश्रमं न ददर्श प्रदिच्छिन्नं वाल्मीकतृणकीचकैः पिपीलाकाभिराचीर्णं वेदस्त्वङ्मासशोणिदं तबन्दं तपसा लोकान् यदा प्रापिहिदं रविं विलक्ष्य विस्मितप्राक् प्रहसन् हंसवाहनः ब्रह्मोवाच
उत्तिष्ठोत्तिष्ठ भद्रं ते तपः सिद्धोऽसि काश्यप वरदोऽहम् अनुप्राप्तो व्रियत्तामीप्सितो वरक अद्राक्षं महमेतत्ते हृत्सारं महदद्भुतं दंशभक्षितदेहस्य प्राणाहस्तिषु शेरदा तत्पूर्वयश्चकुर्न करिष्यन्दिच्छापरे निरम्बुर्धारयेत् प्राणान् को वै दिव्यसमाशदं व्यवसायेन तेनेन दुष्करेण मनस्विनां तपोनिष्ठेन भवदा जिदोऽहं दिदिदन्दन तदस्त आशिषः सर्वा ददाम्यसुरपुङ्गव मर्त्यस्य ते अमर्त्यस्य दर्शनं नाफलं मम नारद उवाच इत्युक्त्वादिबभो देवो भक्षिताङ्गं पिपीलिकैः कमण्डलूजन्नेलेनौक्ष दिव्येनामोकरादसा सत्तल्कीजवल्मीकात् सक ओजो बलान्वितः सर्वावयवः सम्पन्नो वज्रसंहननो युवा ऊतिस्तप्तहेमाभो विभावः सूरिवैदसः स निरीक्षाम्बरे देवं हंसवाहनमवस्थितं ननाम शिशिरा भौमौ तदर्शनमहोत्सवः उद्धाय प्राञ्जलिप्रह्वा ईक्षमाणो दृशा विभुं हर्षाश्रुपुलगोद्भेदो गिरा गद्गदया गृणात् हिरण्यकशिपुरुवाच कल्पान्ते कालसृष्टेन योऽन्देन तमसावृतम् अभिव्यन्नजगद्दिदं स्वयं ज्योतिस्वचोचिषाम् आत्मना त्रिवृता चेदं सृजत्यवधिलुम्बदी रजःसत्त्वतमो धाम्ने पराय महते नमः नम आद्याय बीजाय ज्ञानविज्ञानमूर्तये प्राणेन्द्रियमनोबुद्धि विकारैर्व्यक्तिमीयुषे त्वमीशेषज्जगदस्ततुश्च प्राणेन मुख्येन पदि प्रजानां चित्तस्य चेत्तेर्मन इन्द्रियाणां पदिर्महान् भूतगुणाशयेशः त्वं सप्ततन्तून् विदनोषि तन्वा त्रया चतुर्प्रोत्रगविद्यया च त्वमेक आत्मात्मवतामनादि अनन्तपारः कविरन्तरात्मा त्वमेव कालो निमिषो जनानाम् आयुर्लाद्यावयवैक्षिणोषि कूढस्थ आत्मा परिमेष्ट्यजो महां त्वं जीवलोकस्य च जीव आत्मा त्वत्तः परं नापरमद्यनेज तेजश्च किञ्चिद्यतिरिक्तमस्ति विद्याकलास्ते तनवश्च सर्वा हिरण्यगर्भोऽसि बृहत्पृष्ठः व्यक्तं विभो स्थूलमिदं शरीरं येनेन्द्रियप्राणमनो गुणास्त्वं भुङ्क्षेत्सिदोदामनिवारमेत्य अव्यक्त आत्मा पुरुषः पुराणक अनन्दाव्यक्तरूपेण येनेदमखिलं तदं चिदच्चित्तियुक्ताय तस्मै भगवते नमः यदि दास्यस्य विद्मतान् वरान् मे वरदोत्तम भूदेव्यस्त्वद्विश्रेष्ठ्येभ्यो मृत्युर्मानुर्मून्मम प्रभो नान्तर्बहिर्दिवा नक्तम् अन्यमास्पदिचायुधैः न भूमौ नाम्बरे मृत्युर्न नरैर्न मृगैरपि व्यस्युर्भिर्वासुमद्भिर्वा सुरासुरमहोरगैः अप्रतिद्वन्द्वतां युद्धे ऐकपत्यं च देहिनां सर्वेषां लोकपालानां महिमानं यदात्मनः तपो योगप्रभावाणां यन्नैरिष्यति कर्हिचित् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तस्कन्धे हिरण्यकशिपो वरयोजनं नाम तृतीयोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द